या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हृतपापबन्धं वाराणसीनाथमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। श्रीविश्वनाथो विजयतेतराम्। पुनः अद्य समुपस्थितोऽस्मि वैयाकरणसिद्धान्तकौमुद्याः अध्यापनार्थम्। अत्र दशमपाठरूपेण तत्र भवन्तः जानन्त्येव मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इति मङ्गलाचरणोपरि विचारः प्रचलति। मङ्गलाचरणोपरि विचारः चरमावस्थायामेव वर्तते। यतोहि संक्षेपेण अस्माभिः प्रतिपाद्यते। यतोहि अग्रेपि पाठः गच्छेत्, अन्यथा तु अत्रैव एकमासात्मकः कालः यः भवति तस्य कालस्य व्यपगतिः स्यात्। अतः तत्र अग्रेपि गच्छेत् धिया अतिसंक्षेपेण प्रतिपाद्यते। तत्र पुनः समूहस्य अस्य संस्थापकानां परमपूज्यानां गुरुकल्पानाम् आभारं प्रकटयामि। ततः अत्र ये समुपस्थिताः सन्ति श्रोतारः विद्वांसः, तेषां समेषां स्वागतं करोमि, स्वागतं व्याहरामि। पुनश्च विषयं प्रति गच्छामः। तर्हि भवन्तः जानन्त्येव मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इति मङ्गलाचरणे विचारः प्रचलति। तत्रापि वैयाकरणसिद्धान्तकौमुदीयं विरच्यते इत्यत्र वैयाकरणसिद्धान्तकौमुदी उपरि विचारः प्रचलमानः वर्तते। तत्र वैयाकरणसिद्धान्तिति एतेषां पदानां पदार्थानां च विचारः सञ्जातः। अधुना कौमुदी व्याकरणमधीते वेत्ति वा, व्याकरणमधीते वेत्ति वा इति वैयाकरणः। अवैयाकरणानां सिद्धान्तः वैयाकरणसिद्धान्तः इति एवं रूपः विचारः सञ्जातः वर्तते। अधुना कौमुदी उपरि विचारः प्रचलति। तत्र कौमुदी कः पदार्थः? यथा व्याकरणम् इत्यस्य शब्दस्य कः पदार्थः, तथैव जिज्ञासा भवति भो कौमुदी इति पदस्य, कौमुदी इति शब्दस्य कः पदार्थः? तत्र मया उक्तं ह्यः पाठे यत् कौमुदी पदस्य अर्थः चन्द्रिका वर्तते। न हि अहं वदामि इति अमरकोशकारः वदति। व्याख्याकारः कः वदति? शास्त्रे लिखितं वर्तते, शास्त्रेषु यदि अनुमोदितं वर्तते तदेव व्याख्याकारः तमेव विषयं वदति। एतत्तु सर्वं शास्त्रेषु प्रतिपादितं वर्तते। गतदिने एके आचार्याः तत्र प्रश्नं कृतवन्तः, भो कौमुदी पदस्य साहचर्येणैव ग्रन्थार्थः भविष्यति। यतोहि मया उक्तं वर्तते कौमुदी पदस्य अर्थः कः लक्षणया
ग्रन्थः वर्तते न तु शक्त्या। कौमुदीपदस्य शक्त्या कः अर्थः भवति तर्हि चंद्रिका। यतोहि कोशकारेण किं कुत्रार्थे शक्तिः निर्धारिता वर्तते। तर्हि ज्योत्स्नारूपे अर्थे चंद्रिका कौमुदी ज्योत्स्ना इत्यमरः इत्यनेन तत्र चंद्रिका ज्योत्स्ना कौमुदी पदार्थः ज्योत्स्नारूपे अर्थे कौमुदी पदस्य शक्तिः इत्यादिना तत्र अमरकारेण कौमुदी पदस्य ज्योत्स्नारूपे अर्थे शक्तिः निर्धारिता वर्तते। तस्मात् कौमुदी पदस्य अर्थः कः, शक्यः कः, तर्हि अविधेयः कः इति चेत् कौमुदी चंद्रिका ज्योत्स्ना न तु ग्रन्थः। तर्हि ग्रन्थः अर्थः कथम् आगच्छति तत्रापि मया उक्तं। तत्र कथं लक्षणा, यतोहि अन्वयानुपपत्तौ लक्षणा भवति। तत्र अन्वयस्य अनुपपत्तिः नास्ति चेत् वदामि तत्र अन्वयस्य अनुपत्तिः वर्तते, यतोहि अथवा तात्पर्यानुपत्तौ अलक्षणा भवति। तथा च तत्र भट्टोजीदीक्षित कर्तृनिरूपिकाया विरचनक्रिया वर्तते। तस्यां क्रियायां कौमुदी पदार्थस्य कर्मत्वेन अन्वयः न संभवति। अतः तत्र किं भवति, अन्वयः अनुपपन्नः वर्तते। तस्मात् तत्र कौमुदी पदार्थ, यतोहि ज्योत्स्ना रूपाया कौमुदी वर्तते, तस्य कर्ता भट्टोजीक्षितः न संभवति। तस्मात् भट्टोजीक्षित कर्तृकाया विरचनक्रिया वर्तते, कर्तृता निरूपिकाया विरचनक्रिया वर्तते। तत्र कौमुदी पदार्थस्य ज्योत्स्ना रूपस्य तत्र अन्वयः न संभवति। यतः अन्वयः अनुपन्नः इति धिया तत्र किं भवति, लक्षणा भवति। कौमुदी पदस्य कुत्र लक्षणा भवति, तर्हि ग्रन्थरूपे स्वसदृशे लक्षणा भवति, सदृशे ग्रन्थे लक्षणा भवति। अतः अत्र सादृश संबंधेन लक्षणा वर्तते। तस्मात् अत्र गौणी लक्षणा वर्तते कौमुदी पदे। अतः लक्षणया एव कौमुदी पदं कस्यार्थस्य उपस्थापकं भवति, तर्हि ग्रन्थरूपस्य अर्थस्य उपस्थापकं भवति कौमुदी इति पदं। कया शक्त्या, कया वृत्त्या, लक्षणया न तु शक्त्या। कथं, यतोहि कौमुदी पदस्य तत्रार्थे शक्तिरेव नास्ति। कश्चित् पृष्टः, भो कौमुदी पदस्य साहचर्येण किं भविष्यति वैयाकरण सिद्धान्तस्य, यतोहि वैयाकरण सिद्धान्तानां तु पेटिका अर्थः तत्र विवक्षितः वर्तते। यत्र वैयाकरणानां सिद्धान्ताः भवन्ति स किं भवति, ग्रन्थः एव भवति, चन्द्रिका तु न भवितुम् अर्हति। तस्मात् साहचर्येण किं भवति, तत्र कौमुदी पदस्य अर्थः ग्रन्थः भविष्यति। तर्हि शक्त्या एव स्वीक्रियतां, किमर्थं लक्षणया स्वीक्रियते इति प्रश्नकर्तॄणाम् आशयः वर्तते। तत्र वदामि, यथा सशंख चक्रो हरि इत्यत्र हरि शब्दस्य अर्थः कः भवति, विष्णुरूपः अर्थः। कथं, शंख चक्र इति साहचर्या। यद्यपि हरि शब्दः नानार्थकः वर्तते, तथापि सशंख चक्रो हरिः इत्यत्र हरि शब्दस्य अर्थः कः वर्तते, विष्णुरूपः अर्थः। किमर्थं, तर्हि सशंख चक्रः इति साहचर्यात्। यतोहि शंखचक्रयुक्तः कः भवति, भगवान् विष्णुरेव भवति। अतः तत्साहचर्यात् किमस्ति, शास्त्रेषु वर्णितं वर्तते। यतोहि का देवता, किं शस्त्रयुक्तं भवति इति एतत् सर्वं कथं ज्ञायते, तर्हि शास्त्रादेव ज्ञायते। शास्त्रेषु महापुराणेषु पुराणेषु सर्वत्रैव उपपुराणेषु च सर्वत्रैव वर्णितं वर्तते। एतच्छास्त्रयुक्तः अयं वर्तते, एतच्छास्त्रयुक्तः अयं वर्तते इति एवं रीत्या किं कर्तुं शक्यते, तत्र ज्ञानं भवति। अतः सशंखचक्रः कः वर्तते, विष्णुः। अतः सशंखचक्रः विष्णुः, हरिः इत्यत्र हरिशब्दस्य अर्थः कः भवति, विष्णुरूपः अर्थः। कथं, साहचर्यात्। अतः तथैव अत्र वैयाकरणसिद्धान्ते इति साहचर्यात् कौमुदी पदस्य अर्थः कः भविष्यति, ग्रन्थः। कथं न स्वीक्रियते इति लक्षणया कथं कौमुदी पदस्य ग्रन्थः इत्यर्थः स्वीक्रियते, शक्त्या एव किमर्थं न स्वीक्रियते इति मन्येऽहं तेषाम् आशयः वर्तते, तेषाम् आशयः आसीत्। तत्र वदामि, नास्ति, एवं नास्ति। तत्र बहु वैषम्यं वर्तते।
यद्यपि ते जानन्ति तथापि एवमेव कुर्वन्ति। अतः किम् अस्ति, भेदः वर्तते, महान् भेदः वर्तते। पश्यन्तु, हरि इत्यत्र किं वर्तते, हरिशब्दस्य कोशेन तत्र बहवर्थे शक्तिः निर्धारिता वर्तते। तस्मात् हरिशब्दः शक्त्या एव बहवर्थस्य बोधकः वर्तते। हरिशब्दः शक्त्या एव बहवर्थस्य बोधकः वर्तते, यतो हि कोशेन तस्य शक्तिः बहवर्थे निर्धारिता वर्तते। यथा च तटन् त्रिषु इत्यत्र तटशब्दे त्रिषु अर्थत्रय निरूपिता शक्तिः तटशब्दे निर्धारिता वर्तते कोशेन। तस्मात् अर्थत्रयस्य बोधः कस्य केन भवति, कया भवति, तर्हि शक्त्या एव भवति, यतो हि कोशेन निर्धारितं वर्तते। हाँ, अब कुत्र कस्य अर्थस्य बोधः भवति, अत्र सहायकाः भवन्ति संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिंगं शब्दान्यस्य सन्निधिः सामर्थ्यमुचितिदेशः कालव्यक्तिस्वरादयः शब्दार्थस्य अनवच्छेदे विशेष स्मृति हेतवः। शब्दार्थस्य अनवच्छेदे इत्युक्ते तात्पर्य संदेहे सति, अर्थात न तु एते शक्ति निर्णायकाः भवन्ति, शक्तेः बोधकाः न भवन्ति, किन्तु यदि तात्पर्यस्य निर्णयः न भवति संदेहात्, अत्र हरिपदेन कः अर्थः बोधव्यः, अत्र तटपदेन कः अर्थः बोधव्यः, तदा सहचर्यादयः किं कुर्वन्ति, साहचर्यादयः शक्तेः तात्पर्यं ग्राहयन्ति, बोधयन्ति। कियत्र हरिपदेन सशङ्खचक्रिति साहचर्यात् हरिपदेन विष्णुरूपः अर्थः वक्तुः, विष्णुरूपे अर्थे वक्तुः तात्पर्यं वर्तते। विष्णुरूपः अर्थः बोधव्यः हरिपदेन इति वक्तुस्तात्पर्यं वर्तते इति एते तात्पर्य निर्णायकाः भवन्ति, न तु शक्तेः बोधकाः सन्ति। शक्तिबोधकः तु व्याकरणमस्ति, कोश वर्तते इति एते एव किमस्ति, शक्तिबोधकाः सन्ति। शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्यात् व्यवहारतश्च वाक्यस्य शेषात् विवृतेर्वदन्ति सान्निध्यतः सिद्धपदस्य वृद्धा। तर्हि कोशे कुत्रापि कोशे इत्यादि स्थलेषु शास्त्रेषु कौमुदीय पदस्य भावार्थेषु प्रयोगः न दृश्यते। कौमुदी पदस्य अर्थात् कोशकारेण किं निर्धारितं वर्तते, चंद्रिका, ज्योत्स्ना। तस्मात् कौमुदी पदं शक्त्या कस्यार्थस्य उपस्थापकः भवति, चंद्रिका रूपस्य अर्थस्य, ज्योत्स्ना रूपस्य अर्थस्य, न तु ग्रंथ रूपस्य अर्थस्य कौमुदी पदं शक्त्या उपस्थापयति। तस्मात् शक्त्या कौमुदी पदेन ग्रंथ रूपस्य अर्थस्य बोधः नैव कर्तुं शक्यते। तत्र प्रसिद्धार्थात् भिन्नः अर्थः एव बोधः यदा भवति, प्रसिद्धः यः अर्थः भवति तदभिन्नः यः अर्थः भवति, तत्र लक्षणा भवति। यद्यपि वैयाकरणानां मते तु शक्तिरेव वर्तते, शक्तिः तत्र शब्देषु तत्र प्रसिद्धा शक्ति भवति, एका च अप्रसिद्धा शक्ति भवति। तत्र प्रसिद्धा शक्ति अप्रसिद्धा शक्ति लाक्षणिक शब्देषु स्वीक्रियते, तस्मात् तत्र लक्षणा नास्ति इति बहुधा तत्र प्रपञ्चितं वर्तते। किन्तु कौमुदी इत्यत्र यदि अन्यस्य अर्थस्य शक्यार्थातिरिक्तार्थस्य बोधः भवति चेत् लक्षणा भवति इति अलङ्कारिकैः सर्वत्रैव व्यवह्रियन्ते। सर्वैश्च तत्तदस्थलेषु व्यवह्रियन्ते च। अतः ज्ञायते यत् किमस्ति, कौमुदीपदेन अत्र ग्रन्थरूपस्य अर्थस्य लक्षणया एव बोधः कर्तुं शक्यते। अतएव शास्त्रेषु कौमुदीपदे लक्षणा स्वीकृतं वर्तते। अन्यथा तु शक्त्या एव बोधः स्यात् तर्हि तत् स्वीकरणं व्यर्थमेव स्यात्। किन्तु शास्त्रेषु लक्षणां स्वीकृत्यैव कौमुदीपदेन तत्र ग्रन्थरूपस्य अर्थः स्वीकृतः वर्तते। तस्माद् अवश्यमेव लक्षणया एव कौमुदीपदेन ग्रन्थरूपस्य अर्थस्य बोधः करणीयः।
न तु शक्त्या। तस्मादत्र कौमुदी पदस्य लक्षणा क्रियते कुत्र? कौमुदी सदृश ग्रंथे। वदति भो सादृश्यं कुत्र भवति जानाति? किं नाम सादृश्यं? प्रथमं सादृश्यस्य लक्षणं वदत्। तर्हि वदामि तद्भिन्नत्वे सति तदगत भूयो धर्मवत्वं सादृश्यं। तद्भिन्नत्वे सति तदगत भूयो धर्मवत्वं सादृश्यं यथा चंद्रमुखयोः सादृश्यं वर्तते। तर्हि पश्यन्तु मुखं किं वर्तते? चंद्रभिन्नोऽपि वर्तते। अतः तद्भिन्नत्वे सति इति मुखे वर्तते। तद्युक्ते चंद्र तद्भिन्नत्वं मुखे अस्ति नास्ति वा? अस्त्येव। अतः तद्भिन्नत्वे सति इति गतं मुखे। तदगत भूयो धर्मवत्वं तद्युक्ते चंद्र तदगत भूयो धर्माः के सन्ति इति चेत् आह्लादजनकत्वरूपः धर्मः तद्धर्मवत्वमपि कुत्र अस्ति? मुखे वर्तते। अतः तद्गत भूयो धर्मवत्वमपि कुत्र वर्तते? मुखे अस्ति। अतः तत्र सादृश्यं गच्छति। अतः चंद्रसदृशं मुखम् इति व्यवहारः भवति। तद्वदेव अत्रापि कौमुदी इत्युक्ते ज्योत्स्ना तत्सदृशः ग्रन्थः इति कथं भवितुमर्हति भो? यतोहि कौमुदी तु अत्र सादृश्यं च केन धर्मेण गृह्यते इति जिज्ञासा भवति। कथं सादृश्यम्? अत्रापि सादृश्यलक्षणस्य संघटनं कुर्वन्तु। यतोहि सादृश्यस्य तु तर्हि तत्र वदति किमस्ति? प्रकाशकत्वेन, तापसामकत्वेन, आह्लादजनकत्वेन, तापजनकत्वेन वा अथवा विरहि जन दुख दातृत्वेन वा किं क्रियते? विरहि जन दुख दातृत्वेन वा अत्र सादृश्यं गृहीतुं शक्यते। कथम् इति चेत् वदामि। तत्र चंद्रे किं किमस्ति प्रथमं पश्यन्तु। चंद्रः किं करो अथवा ज्योत्स्ना किं करोति इति चेत् अर्थं वस्तूनां प्रकाशं करोति। रात्रौ यदा चंद्रः भवति तदा किं भवति? अर्थानां वस्तुरूपाणां विषयाणां प्रकाशः भवति। अतः ज्योत्स्नायां किं वर्तते? प्रकाशकत्वं वर्तते, अर्थप्रकाशकत्वं वर्तते। अधुना पश्यन्तु ग्रन्थे अस्ति अर्थप्रकाशकत्वं न वर्तते वा? तर्हि भवन्तः जानन्ते वा? कौमुदी अपि किं करोति? वैयाकरण सिद्धांत तत्त्वानां प्रकाशं करोति, बोधयति। वैयाकरण सिद्धान्तस्य तत्त्वान् बोधयति इति धिया वैयाकरण इयं कौमुदी ग्रन्थः अपि किं करोति? अर्थस्य प्रकाशं करोति। तस्मात् किं वर्तते? अर्थप्रकाशकत्वं ज्योत्स्नायामपि वर्तते। अर्थप्रकाशकत्वं किं वर्तते? सिद्धांत कौमुदी रूप या ग्रन्थः वर्तते तत्रापि वर्तते। अतः अपि च आह्लादजनकत्वं तापसामकत्वं वा आह्लादजनकत्वेन तापसामकत्वेन च सादृश्यं गृह्यते। कथम् इति चेत् किमस्ति? कौमुदी ज्योत्स्ना किं करोति? यदा कवयः वदन्ति यत् किं भवति? यदा रात्रिकाले किं भवति? चंद्रोदयः भवति। तदा किं भवति? रविकिरणेन ये संतप्ताः जनाः भवन्ति तेषां संतप्तानां जनानां यः क्लेशः भवति, तापः भवति, तस्य निवारणं करोति। शीतलप्रदानेन तस्य निवारणं करोति इति धिया तापसन्तापस्य यदा हारणं करोति, तापं नाशयति,
चेत् किं भवति? आह्लादः भवति, सुखं भवति। अतः तापसन्तापकत्वम् आह्लादजनकत्वं च कुत्र वर्तते? चन्द्रिकायां वर्तते, कौमुद्यां वर्तते। ग्रन्थेऽपि अस्ति नास्ति वा? तर्हि पश्यन्तु, अस्त्येव। यतोहि ग्रन्थः अपि किं करोति? तर्हि भाष्यादि दुरूह ग्रन्थाः ये सन्ति, भाष्यादि दुरूह ग्रन्थाः ये सन्ति, येषां बोधः अति काठिन्येन भवति। तेषां ग्रन्थानां पठनेन किं भवति? यः ये क्लेशयुक्ताः भवन्ति तेषां किं करोति? वैयाकरणसिद्धान्ततत्त्वानाम् अथवा तेषामेव ये सिद्धान्ताः भवन्ति तेषाम् एव अनायासेन अयं ग्रन्थः बोधयति। अतः तदा यदा तत्त्वानां बोधः भवति तेषां जनानां, तदा ते जनाः किं भवन्ति? सुखिनः भवन्ति, तापस्य नाशः भवति, अपि च प्रसन्नाः भवन्ति। अतः एवं रीत्या तापसन्तापकत्वम् आह्लादजनकत्वमपि कुत्र वर्तते? ग्रन्थेऽपि वर्तते। तस्मात् यथा चन्द्रिकायां किं वर्तते? प्रकाशकत्वं वर्तते, अर्थप्रकाशकत्वं वर्तते, तथैव अत्र किं वर्तते? ग्रन्थेऽपि वर्तते। यथा च चन्द्रिकायाम् आह्लादजनकत्वं वर्तते, तापसामकत्वं वर्तते, तथैव ग्रन्थेऽपि किं वर्तते? आह्लादजनकत्वं वर्तते, तापसामकत्वं वर्तते। तापजनकत्वम् अथवा विरहिजन दुःखदातृत्वं वा कथं वर्तते चन्द्रिकायाम् इति चेत् वदामि। चन्द्रिका किं भवति? कवयः वदन्ति कि विरहिजनं दुःखं ददाति, विरहिजनानां कृते दुःखं प्रददाति। अतः अत्र किं वर्तते? इयमपि कौमुदी तापजनकत्वं तत्र भवति चन्द्रिकायां ज्योत्स्नायां। तथैव प्रकृतस्थले ग्रन्थेऽपि किं वर्तते? तापजनकत्वमस्ति नास्ति वा? विरहिजन दुःखदातृत्वमस्ति नास्ति वा? तर्हि अस्त्येव। यतोहि यः कौमुदी इत्यादि ग्रन्थानाम् अध्ययनं न कृतवान्, कोशादि ग्रन्थानां च अध्ययनं न कृतवान्, तस्य कृते अवबोधः न भवति, सुखेन अनायासेन बोधः न भविष्यति। तस्मात् तान् किं करोति? दुःखं तु प्रददात्येव। अपि च यः किं करोति? एकमासं पठति, 2 दिनं 3 दिनं वा पठति, मासस्य दुरधीते, तस्य किं भवति? तस्यापि दुःखं ददाति, तापं ददाति। यतोहि पुनः यः अग्रे आगत्य पठति चेत् किमपि नागच्छति, सर्वं विस्मृतं भवति। अतः तस्यापि किं करोति? तापं ददाति, दुःखं ददाति। अतः तं विरहिजनमपि दुःखं ददाति। अयं ग्रन्थः अपि विरहिजनं दुःखं ददाति इति धिया विरहिजन दुःखदातृत्वेनापि सादृश्यं गृहीतुं शक्यते। तस्मादत्र भूयो धर्माः सन्ति। ज्योत्स्नावृत्तिये धर्माः भूयो धर्माः तदवत्वमत्र ग्रन्थेऽपि वर्तते। भूयो धर्मवत्वम् इति किमर्थम् उच्यते? यदि भूयो धर्मवत्वम् इति नोच्यते तदा किं भवति? सिंहसदृशः काकः, सिंहो काकः इति प्रयोगापत्तिः, सिंहो काकः इति प्रयोगापत्तिः। कथं? यतोहि सिंहसदृशः काकः इति न स्यात्, तदर्थमेव किं क्रियते? भूयो तदगत भूयो धर्मवत्वम् इति प्रदीयते। किन्तु सिंहसदृशः यदि प्रदीयते तदा किमस्ति? सिंहवृत्तिये भूयो धर्माः सन्ति, तद्धर्मवत्वं तु काके नास्त्येव। अतः सिंहो काकः इति
अतएव कुत्रापि शास्त्रेषु नोपलभ्यते सिंहो माळवकः इति तु उपलभ्यते, सिंहः पुरुषः इति तु उपलभ्यते, किन्तु सिंहो काकः इति एतादृशः प्रयोगः नोपलभ्यते। किमर्थं? भूयो धर्मवत्वम् इति विशेषणप्रदानेनैव एतेषां प्रयोगानां वारणं भवति, एते प्रयोगाः न भवन्ति। तस्मात् इदं सिद्धं जातं यद् तद्भिन्नत्वे सति तद्गत भूयो धर्मवत्वम् इत्यस्यापि विचारः सञ्जातः वर्तते। यद्यपि यत्र बहु यतो तद्भिन्नत्वम् इति किमर्थम् उच्यते तदा वदति भो यदि तद्भिन्नत्वम् इति न दीयते तर्हि चन्द्रस्य चन्द्रे सदृशापत्तिः, चन्द्रः चन्द्रसदृशः स्यात्, चन्द्रोऽपि चन्द्रसदृशः स्यात्। यतोहि तद्भिन्नत्वे स्थितिः इति नोपादीयते चेत् लक्षणं भवति तदगत भूयो धर्मवत्वम्। चेत् तदगत भूयो धर्मवत्वम् इति चेत् चन्द्रगत भूयो धर्मवत्वं तु चन्द्रे अस्त्येव, तस्मात् चन्द्रसदृशः चन्द्रः स्यात्। अतः चन्द्रस्य सादृश्यं चन्द्रेऽपि स्यात् इति धिया तद्भिन्नत्वम् इति देयमेव, तद्भिन्नत्वम् इति विशेषणं देयं। तदा चन्द्रभिन्नः चन्द्रः न वर्तते। अतः तद्गत भूयो धर्मवत्वस्य विशेषणाभाव प्रयुक्त विशिष्टाभावस्य सत्वात् किं न भवति तत्र लक्षणं न गच्छति चेत् चन्द्रे सादृश्यं न भवति। यद्यपि अत्रापि दोषः वर्तते। गगनं गगनाकारः, सागरं सागरोपमः। राम रावणयोः युद्धं राम रावणयोरिव गगनं गगनाकारः सागरं सागरोपमः इत्यादि स्थलेषु किं न स्यात् उपमालङ्कारः वर्तते, सादृश्यं वर्तते, किन्तु अत्र न भवितुमर्हति। यतोहि तद्भिन्नत्वे इत्यस्य अर्थः अपि वर्तते यद् अनियोगिता सम्बन्धेन तद्गत भूयो धर्मवत्वम्। चेत् तद्भिन्नत्वम् इति वदतु अथवा अनियोगिता सम्बन्धेन तद्गत भूयो धर्मवत्वम्। अनियोगिता सम्बन्धेन यथा चन्द्रस्य चन्द्रे सादृश्यं न भविष्यति, यतोहि चन्द्रवृत्ति ये धर्माः भवन्ति ते अनियोगिता सम्बन्धेन कुत्र भवन्ति? यत्र सादृश्यं गृहीतुम् इष्यते चिकीर्षितः भवति तत्रैव किं भवति? अनियोगिता सम्बन्धेन ते धर्माः भवन्ति। तत्र चन्द्रस्य सादृश्यं चन्द्रे यदि इष्यते तर्हि किं भवति? तत्र चन्द्रवृत्तिधर्माः अनियोगिता सम्बन्धेन चन्द्रे न भवन्ति, अपि चन्द्रे तु केन सम्बन्धेन भवन्ति? प्रतियोगिता सम्बन्धेन। अतः तद्भिन्नत्वे सति इति वदतु अथवा अनियोगिता सम्बन्धेन तदगत भूयो धर्मत्वम् इत्यपि वक्तुं शक्यते। तस्मात् अत्र पश्यन्तु गगनं गगनाकारम्, अत्र किं न भविष्यति? सादृश्यं न भविष्यति, यतोहि तद्भिन्नत्वं नास्ति। गगनात् गगनः भिन्नः न वर्तते, तस्मात् अत्र सादृश्यं गृहीतुं न शक्यते। अतः तद्भिन्नत्वे सति इति किमर्थम् उपादीयते? उपादाने सति दोषः। तर्हि वदन्ति तत्रापि भो कवयः भवन्ति, शास्त्रवेत्तारः भवन्ति, ते तु अवश्यमेव मार्गम् अन्वेषयन्ति, मार्गान्तरम् अन्वेषयन्ति। तथा च अत्र किमस्ति वदन्ति ते भो यद्यपि गगनस्तु एकेव वर्तते, अतः गगनात् गगनः भिन्नः कथं भवितुमर्हति? गगनात् गगनः भिन्नः भवितुं न अर्हति गगनस्य एकत्वात्। किन्तु वदन्ति ते भो भविष्यति युगभेदात्। क्या? युगानां तु भेदः वर्तते एव, त्रेता द्वापर कलयुग इत्यादि युगानां तु भेदः वर्तते एव। अतः तत्तद् युग विशिष्टः गगनः भिन्नः युगभेदात् गगनोऽपि भिन्नः स्वीक्रियते। तत्तद् युगभेदात् गगनः भिन्नः भवति। अतः तद् भिन्नत्वे सति एकस्मात् गगनात् एकस्मिन् गगने किं भेदः सम्भवति? युगभेदात्। अतः तत्र सादृश्यं गच्छति। अतएव उपमालङ्कारस्य उदाहरणं तत् सम्भवति। अथवा तत्र अनन्वयः अलङ्कारः अथवा तद्गत भूयो धर्मत्वम् इत्येव केवलम् उच्यताम्। अथवा तत्र यदि
तद्भिन्नत्वे सति उच्यते, अतः तत्र उपमालङ्कारः न सम्भवति, अत एव तस् अनन्यालङ्कारस्य उदाहरणं वर्तते इति। एतत् सर्वं शास्त्रेषु विचारः वर्तते, बहुधा विचारः वर्तते। तत्र यदि करोमि चेत् सादृश्योपरि एव विचारः भविष्यति, अतः तं त्यक्त्वा अधुना किं करोमि, तं विषयं परित्यज्य अधुना वैयाकरणसिद्धान्तकौमुदी तत्र कौमुदीपदस्य ग्रन्थ कौमुदी ज्योत्स्नायाः ग्रन्थे सादृश्यं वर्तते। अर्थप्रकाशकत्वेन, तापसामकत्वेन, आह्लादजनकत्वेन, विरहजनदुःखदातृत्वेन, तापजनकत्वेन वा एभिः नानाधर्मैः सादृश्यं गृहीतुं शक्यते। अत एव किं भवति, कौमुदीपदस्य ज्योत्स्नारूपार्थ कौमुदीपदस्य ग्रन्थे लक्षणा भवति। तर्हि अधुना कौमुदीपदस्य अर्थः कः सञ्जातः वर्तते, चन्द्रिक ज्योत्स्ना सदृश ग्रन्थः। कौमुदीपदस्य अर्थः कः सञ्जातः, यतोहि कौमुदीपदस्य कुत्रार्थे लक्षणा सञ्जाता, कौमुदी सदृश ग्रन्थे। तर्हि ग्रन्थे भवति चेत् तत्र ग्रन्थः एव अर्थः भवति। कौमुदीपदस्य कः अर्थः, ग्रन्थः। यथा गङ्गायां घोषः इत्यत्र गङ्गापदस्य कुत्र लक्षणा भवति, तटे। तर्हि गङ्गापदस्य कः अर्थः, तटः अर्थः। तथैव कौमुदीपदस्य ग्रन्थे लक्षणा भवति इति चेत् कौमुदीपदस्य अर्थः कः सञ्जातः वर्तते, ग्रन्थः। तर्हि अधुना पश्यन्तु, कौमुदीपदं कस्य अर्थस्य वाचकं वर्तते, तर्हि ग्रन्थरूपस्य अर्थस्य वाचकं वर्तते। अस्य प्रश्नस्य उपस्थापनं यद्यपि मया पूर्वमेव कृतं, तथापि पुनः करोमि भो। कौमुदीपदं किं वर्तते, ग्रन्थरूपस्य अर्थस्य बोधकः वर्तते। कौमुदी शब्दः कौमुदीपदं ग्रन्थरूपस्य अर्थस्य बोधकं वर्तते। तर्हि तत्र किमस्ति, ग्रन्थरूपस्य यः अर्थः वर्तते सः पुंस्तविशिष्टः अर्थः वर्तते, न तु स्त्रीत्वविशिष्टः अर्थः। अतः तत्र यत्र स्त्रीत्वार्थस्य प्रतीतिः भवति तत्रैव गीप्टा भवन्ति। अत्र तु किमस्ति, कौमुदीपदम् अधुना पुस्तविशिष्टः यः अर्थः ग्रन्थरूपः अर्थः वर्तते तदर्थस्य वाचकः वर्तते। अतः अत्र किमस्ति, स्त्रीत्वार्थस्य प्रतीतिः नास्ति। तस्मात् कौमुदीपदे कथं भो गीप् भवति, गीप् किमर्थं दृश्यते, तस्य निवृत्तिः किमर्थं न क्रियते, यतोहि कृतमपि निवर्तयन्ति आचार्याः। तस्मात् कथं गीप् प्रत्ययस्य निवृत्तिः न सञ्जाता वर्तते, कथन् अथवा ततः पूर्वमेव गीप् प्रत्ययः न भविष्यति, यतोहि निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति, पूर्वमेव न कुर्वन्ति आचार्याः इति धिया पूर्वमेव किं न भविष्यति, गीप् प्रत्ययः न भविष्यति। यतोहि तस्य स्त्रीत्वः यः निमित्तभूतः वर्तते, स्त्रीत्वार्थः स तु अग्रे लक्षणा कृते सति नङ्क्ष्यमाणः वर्तते। तस्मात् पूर्वमेव किं न भविष्यति, गीप् प्रत्ययः न भविष्यति चेत् कौमुदीपदस्य निष्पत्तिः कथं भवितुमर्हति भो इत्याशङ्कायां वदति। अतः कौमुदीपदे गीप् न भवितुमर्हति। यदि कौमुदीपदस्य लक्षणया ग्रन्थरूपार्थः क्रियते तत्तु अवश्यमेव कर्तव्यमेव। अतः उभयतस्पाशा रज्जु इति वदति। कृते च दोषः, यदि ग्रन्थरूपार्थः क्रियते कौमुदीपदस्य तत्रापि दोषः, यदि च न क्रियते तत्रापि दोषः। तस्मात् कथम् अस्मात् पाशात् अग्रे गन्तुं शक्नोति इति चेत् वदामि भो। अत्र किमस्ति, कौमुदीपदस्य ग्रन्थरूपः अर्थः अस्ति। तत्र कथं गीप् प्रत्ययः इति चेत् ज्योत्स्नायां यत्किमासीत् स्त्रीत्वं वर्तते तत्सादृश्यात् किं क्रियते, तत्रापि स्त्रीत्वम् आरोप्यते ग्रन्थेपि। अतः किं भवति, आरोपित स्त्रीत्वार्थस्य वाचकत्वात् तत्र स्त्रीत्वार्थस्य द्योतता भवति। अतः तत्र भवति गीप् प्रत्ययः। अथवा वैयाकरणानां मते
यद्यपि लक्षणा न भवति तथापि मंजूषायां बहुधा प्रपंचितं वर्तते। शब्दरत्नेऽपि प्रपंचितम् अस्ति यद् शक्यतावच्छेदका आरोपेव लक्षणा इति स्वीक्रियताम्। न हि शक्यसम्बन्धो लक्षणा अपितु शक्यतावच्छेदका आरोपेव लक्षणा। शक्यतावच्छेदका आरोपेव लक्षणा। यथा गंगायां घोषः इत्यत्र पश्यन्तु। गंगायां घोषः इत्यत्र किमस्ति? शक्यं, शक्यः कः वर्तते? प्रवाहरूपः अर्थः। शक्यतावच्छेदक अथवा गंगारूपः अर्थः। शक्यतावच्छेदकं गंगात्वं तस्य आरोपः क्रियते तटे। अतः तटस्यापि वाच्यता केन रूपेण भवति? गंगात्वेन रूपेण तटस्यापि उपस्थितिः भवति। अतः शक्यतावच्छेदक आरोपः आरोपेव लक्षण इति स्वीक्रियताम्। किमर्थं शक्य संबंधो लक्षण इति न स्वीक्रियताम् इति वैयाकरणानाम् उद्घोषः वर्तते। बहुषु स्थलेषु लिखितं वर्तते, मंजूषायामपि बहुधा प्रपंचितं वर्तते। अतः किमर्थं तर्हि किमस्ति प्रकृतस्थलेपि? अतः गंगायां घोष इत्यत्र अतएव गंगा इत्यत्र स्त्रीत्वं तत्रापि वर्तते, अतएव तत्रापि टाप भवति, अतएव गंगायाम् इति भवति। अन्यथा तटरूपार्थः किं वर्तते? पुष्टविशिष्टः अर्थः वर्तते। तदर्थस्य वाचकत्वात् गंगा किं भविष्यति? पुष्टविशिष्टार्थस्य वाचकत्वात् स्त्रीत्वार्थस्य भावात् तत्र किं न भविष्यति? टाप न भविष्यति। तर्हि गंगायाम् इति टापन्तस्य निष्पत्तिः न भवति। अतः कथम्? अतः तत्रापि किं स्वीक्रियताम्? शक्यतावच्छेदकस्य गंगात्वस्य तटे आरोपात् तत्र गंगात्वेनैव तटस्य भानं भवति। अतः तत्र स्त्रीत्वार्थस्य बोधः भवति, द्योतता भवति। अतः तत्र भवति किं? टाप् प्रत्ययः। तथैव प्रकृतस्थलेऽपि शक्यतावच्छेदकं ज्योत्स्नात्वं तस्यैव किं क्रियते? ग्रन्थे आरोपः क्रियते। शक्यतावच्छेदकं शक्य ज्योत्स्ना वर्तते, शक्यतावच्छेदकं ज्योत्स्नात्वं वर्तते, तस्य आरोपः क्रियते कुत्र? ग्रन्थे। तस्मात् ग्रन्थस्य प्रतीतिः ज्योत्स्नात्वेनैव भविष्यति। केन रूपेण भविष्यति? ज्योत्स्नात्वेनैव रूपेण भविष्यति। तस्मात् ज्योत्स्ना तु कः वर्तते? स्त्रीत्व विशिष्टार्थः वर्तते। अतः स्त्रीत्वार्थस्य प्रतीतिः भवति। अतः तत्र किं भवति? टाप भवति, नास्त्यनुपपत्तिः। ए गी प्रत्ययः भवति, नास्त्यनुपपत्तिः। अत्र गी प्रत्ययः गंगायां घोष इत्यत्र टाप प्रत्ययः। तस्मात् नास्त्यनुपपत्तिः इति ग्रन्थकाराणाम् आशयः वर्तते। तस्मात् अधुना संजातः इदं संजातं यत् कौमुदीपदस्य अर्थः भवति ज्योत्स्नात्वविशिष्टः ग्रन्थः, अथवा किं भवति? ग्रन्थः एव अर्थः भवति। तत्र अत्यन्तसादृश्यात् किं भवति? तत्र ज्योत्स्नायाः आरोपः क्रियते, ज्योत्स्नात्वस्य आरोपः क्रियते, अथवा ज्योत्स्नागत स्त्रीत्वस्य आरोपः क्रियते। अत्यन्तसादृश्यात्, सादृश्यमूल आरोपः क्रियते, तथापि स्त्रीत्वस्य प्रतीतिः भविष्यति। तस्मात् कौमुदीपदस्य ग्रन्थार्थः कौमुदीपदं किं भविष्यति? ज्योत्स्नात्व विशिष्ट ग्रन्थस्य वाचकं भवति, अथवा कौमुदी शब्दः किं भवति? ग्रन्थस्यैव वाचकः भवति। तत्र स्त्रीत्वस्य आरोपः क्रियते अत्यन्तसादृश्यात् इति धिया तत्र स्त्रीत्वार्थस्य सत्त्वात् भवति। तत्र गी प्रत्ययः कौमुदी इति पदस्य निष्पत्तिः भवति। इतोपि वदामि भो, एकस्तु अर्थः संजातः वर्तते। अधुना कौमुदीपदस्य अर्थः कः? ग्रन्थः। प्रथमं किम? शक्यार्थः कः? चन्द्रिका। शक्यार्थः कः? चन्द्रिका। और लक्ष्यार्थः कः? ग्रन्थः। अन्यदपि वदामि, बहुपक्षाः शास्त्रेषु वर्णिताः वर्तन्ते। तत्र कौमुदीपदस्य अर्थः
विष्णुः अपि भवितुमर्हति। कौमुदीपदस्य अर्थः तु गदा भवितुमर्हति, शक्यार्थः कः भवितुमर्हति? गदा। अथवा कौमुदीपदस्य अर्थः कः? सभा। यथा चंद्रिका भवति तथैव गदापि भवितुमर्हति। कौमुदीपदस्य शक्यार्थः कौमुदीपदस्य शक्यार्थः सभापि भवितुमर्हति। कथम् इति चेत् वदामि भो, शृण्वन्तु। यथा गदा कथं भवति? कौमुदी गदा इति विष्णु भगवतः विष्णोः या गदा वर्तते तस्याः नाम किमस्ति? कौमुदी इति। कौमुदी इत्याख्या गदा वर्तते। कौमुदी इति नामधेया गदा वर्तते। कस्य? भगवतः विष्णोः। तर्हि गदा कथं भवितुमर्हति कौमुदीपदस्य अर्थः इति चेत् वदामि। विवृतेरागच्छति। कौमुदीपदस्य शक्यार्थः गदा इति कथं भवति? विवृतेरागच्छति, व्याकरणादागच्छति। कथमिति चेत् वदामि। कौमुदीपदस्य तत्र कौमुदी इत्यस्य कुमुद इत्यस्य विग्रहः क्रियते। किं? कुम् द्वितीयान्तं क्रियते। कुम् इत्युक्ते पृथिवीं। कुम् पृथिवीं मोदयति हर्षयति वराहावतारेण इति कुमुदः विष्णु। कुमुदः विष्णु। कुम पृथ्वी, जो पृथ्वी को हर्षित करता है, मोदित करता है, आनंदित करता है, आह्लादित करता है। किस रूप में? वराह अवतार में आकर के असुरों के द्वारा पृथ्वी आरक्षित थी। उस समय उसको क्या किया? रक्षण किया। कौन? भगवान विष्णु ने वराह अवतार के रूप में। अतः रक्षण के द्वारा पृथ्वी क्या हो गई? आनंदित हो गई, प्रसन्नित हो गई, नहीं तो दुखी थी पृथ्वी। अतः कुम पृथ्वीं पालयति रक्षयति वराहावतारेण इति कुमुदः विष्णु। और फिर तस्य इयं गदा, तस्य एकदम से क्या कर देना? अण कर दीजिएगा। तो तस्य इयं गदा कौमुदी इति धिया कौमुदी पदस्य अर्थः का गदा। तथैव कौमुदी पदस्य अर्थः सभा इति कथं भवति चेत् वदामि। कुं पृथिवीं मोदयति हर्षयति पालनात्। जो पृथ्वी को आनंदित करता है पालन के द्वारा, उसका लालन पालन करके उसको ठीक से रखता है, तो वही क्या है? कुमुद है। कुमुद माने राजा। कुमुदः राजा। अधुना सर्वकारः। अतः कुमुदः राजा और फिर तस्य इयं सभा इति कौमुदी। कौमुदी इत्युक्ते सभा। राज्ञः सभा, सर्वकारस्य सभा का वर्तते? संसद भवन। यतोहि संसद भवने एव लोकव्यवहारस्य विवेचकाः, लोकव्यवहारः कथं भवेत् इति सर्वं विचारः तत्रैव प्रचलति। लोकव्यवहार शोधिका सभा संसद भवन एव वर्तते, संसद सभा वर्तते। अधुना पश्यन्तु कृषकाणां स्थितिः कथं स्यात्। ते कुत्र किं कुर्वन्तु, कृषिकार्यं कथं स्यात् इत्युपरि अपि विचारं कृतवन्तः। अतः एव बहु भूचालः वर्तते, यतोहि ते कृषकाः न सन्ति। अतः अन्यथैव विचारं कृतवन्तः। अतः एव बहु भूचालः वर्तते, सर्वैः दृश्यते एव। तस्मात् किं क्रियते? अतः लोकव्यवहार शोधिका सभा भवति, है कि नहीं? विष्णु गदा किं करोति? दुष्ट बल विघातिनी भवति। दुष्टस्य ये राक्षस प्रवृत्ति काः भवन्ति, प्रवृत्तिशीलाः भवन्ति, तेषां यद् बलं भवति, तेषां या शक्तिः भवति, तस्य हरणं करोति का? गदा। भगवतः विष्णोः गदा
तर्हि वदति कश्चित् भो यदि कौमुदीपदस्य अर्थः व्याकरणात् किं क्रियते, शक्यः अर्थः यदि स्वीक्रियते गदा, विष्णोः गदा, अथवा कौमुदीपदस्य अर्थः कः स्वीक्रियते, सभा इति, तर्हि ग्रन्थेन सह तस्य सादृश्यं कथं भवति भो? तर्हि वक्तव्यम् अस्ति यथा किं क्रियते, यदि गदा स्वीक्रियते तत्र सादृश्यं कथं भवति, गदया सह ग्रन्थस्य अस्य शब्दात्मकरूपः यः ग्रन्थः वर्तते तेन सह कथं सादृश्यं भवति इति चेत् वदामि, कौमुदी गदा भगवतः विष्णोः गदा या कौमुदी नामधेया गदा वर्तते, सा किं करोति, दुष्टबल विघातिनी भवति, दुष्टस्य या शक्तिः भवति तां शक्तिम् अपहरति, नाशयति, अतः दुष्टबल विघातिनी भवति। तथैव अयं ग्रन्थः अपि किं करोति, दुष्ट ये शब्दाः भवन्ति तान् व्यावर्तयति, व्यावर्त्य द्वारा तान् प्रयोगान् निरस्यति, यतो हि जनानां यदि बोधः भवति एषः शब्दः सुष्ठु वर्तते, एषः शब्दः साधु वर्तते, एषः शब्दः साधु वर्तते, तदा किं कुर्वन्ति जनाः, साधु शब्दस्यैव व्यवहारः कुर्वन्ति, न तु व्यवहारं कुर्वन्ति न तु असाधु शब्दस्य, यतो हि साधु शब्द प्रयोगे धर्मः वर्तते। एकः शब्दः सुप्रयुक्त, एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके च कामधुक् भवति, अतः साधु शब्दस्यैव प्रयोगं कुर्वन्ति न तु असाधु शब्दस्य। तस्मात् दुष्टस्य व्यावृत्तिः सञ्जाता वर्तते, दुष्ट शब्दस्य व्यावृत्तिः अपि भवति अनेन ग्रन्थेन। तस्मात् दुष्टस्य अत्रापि व्यावृत्तिः भवति, अनेनैव दुष्टबल विघातिनी अस्ति, अथवा दुष्टबल विघातकः अयं ग्रन्थः अपि वर्तते। एवं रीत्या तस्मात् कौमुदी अपि दुष्टबल विघातिनी, अयं ग्रन्थश्च दुष्टशब्दानां विघातकः वर्तते। तस्मात् उभयोः सादृश्यं तु वर्तते एव। यदि च कौमुदीपदस्य अर्थः सभा इति भवति तदा कथं सादृश्यं वर्तते ग्रन्थेन सह इति चेद् वदामि, सभा किं करोति, लोकव्यवहारशोधिका भवति। सभा किं करोति, लोकव्यवहारशोधिका भवति। कथं लोकव्यवहारः गच्छेत्, कथं प्रचलेत् इति सर्वं विचारः तत्रैव भवति। अतः लोकव्यवहारशोधिका सभा भवति, राजसभा भवति। तद्वदेव अयं ग्रन्थोऽपि वर्तते। अयं ग्रन्थः अपि व्यवहारं शोधयति, तत्त्वार्थ शब्दार्थस्य व्यवहारं बोधयति। प्रकृत्यर्थः कः, प्रत्यार्थः कः, प्रकृत्यर्थपदेन कः व्यवहारः करणीयः, कः अर्थः व्यवहर्तव्यः, प्रत्यार्थपदेन च कः अर्थः बोधव्यः, कः इति सर्वं कः बोधयति, अयं ग्रन्थः बोधयति। तस्मात् किमस्ति, अत्रापि सभया सह सादृश्यमस्य ग्रन्थस्य वर्तते एव। तस्मात् तत्र लक्षणा कर्तुं ग्रन्थे लक्षणा भवति सादृश्यसम्बन्धेन, तस्मात् कौमुदीपदस्य अर्थः ग्रन्थः आयाति। एवं रीत्या कौमुदीपदस्य अर्थस्य विचारः सञ्जातः वर्तते। कौमुदीपदस्य अर्थः अधुना निष्पन्नः वर्तते। कौमुदीपदस्य अर्थः ग्रन्थः, कया वृत्त्या, लक्षणया वृत्त्या। अतः कौमुदीपदस्य विचारः अधुना सञ्जातः। अस्तु, अब श्वः पुनर्मिलामः। श्वः विरच्यते इति पदस्य उपरि इयम् इति पदं वर्तते, तदुपरि एवञ्च तत्र अनुबन्धाः के भवन्ति इत्यस्मिन् उपरि च विचारः भविष्यति। अतः श्वः प्रयासः भविष्यति यत् समाप्तिः स्यात्। अस्य ग्रन्थः मङ्गलाचरणोपरि विचारः सम्भवतः अतिसंक्षेपेण करिष्यामि चेत् भविष्यति। अग्रे अयुन् इत्यादि अथ संज्ञा प्रकरणम् इत्यादि सर्वं भविष्यति। अस्तु, अद्य एतावदेव उक्त्वा अहं विरमामि। भवन्तः समेषां स्वागतं, धन्यवादः। सर्वेभ्यो नमो नमः। भवन्तः सर्वेपि कुशलिनः भवन्तु इति भगवन्तं विश्वनाथं प्रार्थये, कामये। अस्तु, हरि ओं, नमो नमः।